ॐ श्री परमात्मने नमः। अथ सप्तमोऽध्यायः। ज्ञानविज्ञानयोगः। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं माम् यथा ज्ञास्यसि तच्छृणु। ज्ञानन्तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः। यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायु खं मनो बुद्धिरेव च अहङ्कार इति यें मे भिन्न प्रकृतिरष्टधा। अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां। जीवभूतां महाबाहो ययेदं धार्यते जगत्। एतद्योनीनि भूतानि सर्वाण्युतुपधारय। अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः। प्रणवः सर्ववेदेषु शब्दः के पौरुषं ऋषु। पुण्यो गन्धः पृथिव्याञ्च तेजश्चास्मि विभावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम्। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। बलं बलवतां चाहं कामरागविवर्जितम्। धर्मा विरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावाः राजसस्तामसाश्चये मत्त एवेति तान् विद्धि न त्वं तेषु ते मयि। त्रिभिर्गुणमयैर्भावै देवेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी एषा गुणमये मम मया दुरत्यया। दैवी एषा गुणमयी मम माया दुरत्यया। मामेव ये प्रबध्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः। मायाया प्रहृतज्ञानाः आसुरं भावमाश्रिताः। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन। अर्थो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्ताः एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः। अहं स च मम प्रियः। उदाराः सर्वे एवैते ज्ञानी त्वात्मैव मे मतम्। आस्तितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते। वासुदेवः सर्वमिति सह समहात्मा सुदुर्लभः।
कामैस्तैस्थैरुतज्ञानाः प्रपद्यन्तेऽन्यदेवता तं तं नियममास्तायाः प्रकृत्या नियतां स्वया यो यो यां तनुं भक्तः श्रद्धायार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम् सतया श्रद्धया युक्ताः तस्याराधनमीहते लभते च ततः कामान् मयैवाविहितान्वितान् अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसाम् देवान् देवयजो यान्ति यद्मद्भक्ता यान्ति मामपि देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यते मामबुद्धयः परं भावमजानन्तः मामाव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृताः मूढोऽयं नाभिजानाति लोको मानुजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छा द्वेषः समुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहि निर्मुक्ताः भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृष्णम् अध्यात्मं कर्म चाखिलम् साधिभूताधिदैवम् मां साधियज्ञं च हे विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ अष्टमोऽध्यायः अक्षरब्रह्मयोगः। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तमा अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं खोत्रा देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं नेयोऽसि नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्म उच्यते भूतभावोद्भवकरः विसर्गः कर्म संज्ञितः अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वरा अन्तकाले च मामेव स्मरन्मुक्ता कलेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यय्यैवापि स्मरन् भावं त्यजन्तेऽन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिः मामे वैश्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषदिव्यं याति पार्थानुचिन्तयन् कविः पुराणमनुशासितारम्
अणोरणीयं समनुस्मरेद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः पुरस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रूर्मध्ये प्राणामावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्त्यो ब्रह्मचर्यं चरन्ते तत्ते पदं संग्रहेण प्रवक्षे सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्धाध्यायात्मनः प्राणम् आस्थितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजनदेहं स याति परमं गतिम् अनन्या चेताः सततं यो मां स्मरति नित्यशः तस्यां सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्या पुनर्जन्म दुःखालयमशाश्वतम् नाप्नुवन्ते महात्मानाः संसिद्धिं परमां गताः ब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्राह्मणो विदुः रात्रिं युगसहस्रान्तम् देहो रात्रो विदो जनाः अव्यक्ताद्यक्षयः सर्वाः प्रभवन्त्यहरागमे रात्रागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामं सहेवायं भूत्वा प्रलीयते रात्रागमे वशपार्थ प्रभवत्यः हरागमे परस्तस्मात्तु भावोऽन्यः व्यक्तो व्यक्तात् सनातनः यः सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षरयुक्ताः सुमतमाहु परमां गतिं यः प्राप्य न निवर्तन्ते तद्धामा परमं मम पुरुषस्परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयातयान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरहं शुक्ला षण्मासा उत्तरायणं तत्र प्रयात गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायिनं तत्र चान्द्रावसं ज्योतिः योगे प्राप्य निवर्तते शुक्लकृष्णे गतिहेते जगतः शाश्वते मते एकया यात्यन्नावृत्तिम् अन्याया वर्तते पुनः नैते श्रुतिः पार्थ जानन्योगी मुह्यते कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यफलं प्रतिष्ठम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे
श्री योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टादशोऽध्यायः। ॐ श्री परमात्मने नमः। अथ नवमोऽध्यायः। राजविद्या राजगुह्या योगः। श्रीभगवानुवाच इदं तु ते गुह्यतमम् प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमम् प्रत्यक्षावगम धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धा दानः पुरुषाः धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्यु संसारवर्त्मनि। मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्सानि सर्वभूतानि न चाहं तेष्वस्थिताः न च मत्सानि भूतानि पश्य मे योगमैश्वरम्। भूतभृन्न च भूतस्थः ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्सान्नित्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं ह्यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पाधौ विसृजाम्यहं प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृष्णम् अवशं प्रकृतेर्वशात् न च मां तानि कर्माणि निबध्नन्ति धनञ्जय। उदासीनवदासीनम् असक्तं तेषु कर्मसु मया दीक्षेण प्रकृतिः सूयते सचराचरम्। हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितं परं भावमजानन्तः मम भूतमहेश्वरम्। मोघकर्माणाः मोघज्ञानाविचेतसा राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः माहात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसः ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढौ रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञः स्वदाहमहमौषधम् मन्त्रोऽहमेवाज्यम् अहमग्निरहं हुतं पिताहमस्य जगतः माता धाता पितामहः वेद्यं पवित्रमोङ्कारः ऋक्सामाहिजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासश्चरणं सुहृतो प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् तपाम्यहमहं वर्षं निगृणां मृत्सुजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या मां सोमपापौतपापाः यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकं मश्नन्ति
दिव्यान्निविधेव भोगान् ते तं भुक्त्वा स्वर्गलोकौ विशालम् क्षीणे पुण्ये मत्यलोकौ विशन्ते एवं त्रैधर्मामनुप्रपन्नाः गतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्या विधिपूर्वकम् अहं ये सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ते तत्त्वेनश्छन्दवन्ति ते तत्त्वेनातश्चवन्ति ते यान्ति देवव्रता देवान् पितॄन्यान्ति पितृव्रताः भूतानि यान्ति भूतेज्यः यान्ति मध्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जोषि ददासि यत् यत्तपस्यसि कौन्तेय तत्कुरुष्वमदर्पणम् शुभाशुभफलैरेवम् मोक्षसे कर्म बन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः हे भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् हे भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अपि चेत् सुदुराचारः भजन्ते मामनन्यभाक् साधुरेव समन्तव्या सम्यग्ध्यावसितो वै सः क्षिप्रं भवति धर्मात्मा श्वश्चान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थव्यपाश्रित्य येऽपि स्योपापयोनयः श्रियो वैश्यास्तथा शूद्राः स्तेऽपि यान्ति परां गतिम् किं पुनः ब्राह्मणा पुण्याः भक्ता राजर्षयस्तथा अनित्यमसुखल्लोकम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तः मध्याजी मां नमस्कुरु मामे वैश्यसि युक्तैव आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्या योगो नाम नवमोऽध्यायः। ॐ श्री परमात्मने नमः। अथ दशमोऽध्यायः विभूतियोगः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगणाः प्रभवं नाम हर्षयः अहमादिर्हि देवानां महिर्षाणां च सर्वशः यो मामजजनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थेषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानसम्मोहाः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावः भयं च भयमेव च
अहिंसा समता तुष्टिः तपोदानै यशो यशः भवन्ति भावभूतानां मत्त एव पृथग्विदाः महर्षयः सप्त पूर्वे चत्वारो मनवस्थिता मद्भावा मानसा जाता ये चाताः येषां लोकहिमां प्रजाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहः सर्वस्य प्रभवः अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुद्धा भावा समन्विताः मच्चित्ता मद्गता प्राणाः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगन्तं येन मापुपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवं मजं विभुः आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतद्रुतं मन्ये यन्मामं वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवः न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवाः स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तम भूतभावनभूतेश देवदेव जगत्पते वक्तुमर्हस्य दिव्यात्मा विभूतयः याभिर्विभूतिभिर्लोकान् इमां स्तुं व्याप्य तिष्ठति कथं विद्यामहं योगिं स्वांस्तदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिः शृण्वतो नास्ति मे मृतं श्रीभगवानुवाच अन्तते कथयिष्यामि दिव्या ह्यात्मा विभूतयः प्राधान्यतः कुरु श्रेष्ठ ज्ञास्यन्तो विस्तरस्य मे अहमात्मगुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषु यक्षरक्षसां वसूनां पावकश्चास्मि मेरुश्चिकरिणामहं पुरोदां साञ्चमुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महिष्याणां भृगुरहं गिरामस्मैकमक्षरम् यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयाः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः
गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमास्वानम् उच्चैश्रवसमश्वानां विद्धिर्मामामृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यमः संयमतामहं प्रह्लादाश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहम् वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामशस्त्रभृतामहं जषाणां मकरश्चास्मि श्रोतसामस्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मा विद्या विद्यानां वादः प्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालः धाताहं विश्वतो मुखः मृत्युः सर्व अरश्चामम् उद्भवश्च भविष्यताम् कीर्तिः श्रीवाक्श्च नारीणाम् श्रुतिर्मेधा धृतिः क्षमा बृहत्सामा तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहम् ऋतूनां कुसुमाकरः द्यूतं छलयतामस्मि तेजस्तेजस्विनामहं झयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहम् वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुशना कविः दण्डो धमयतामस्मि नीतिरस्मि जगीषितां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यश्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत्सान् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एतदुद्देशतः प्रोक्तः विभूतिर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशसम्भवम् अथवा बहुनैतेन किं नातेन तवार्जुन विष्टभ्याहमिदं कृष्णम् आकाङ्क्षेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ एकादशोऽध्यायः विश्वरूपदर्शनयोगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्म संनितं यत्त्वयोक्तौ वचस्तेन मोहोऽयौ विगतो मम भवाप्यौ हि भूतानां श्रुतौ विस्तरशो मया त्वत्तः कमलपत्राक्षा माहात्म्यामपि चाव्ययम् एवमेतद्यथा तत्त्वम् अमात्मानं परमेश्वरं द्रष्टुमिच्छामि ते रूपम् ईश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो।
योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोतसहस्रशः नानाविधानि दिव्यानि नानावर्णकृतीनि च पश्यादित्वान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यादृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्तं जगत्कृष्णं पश्याद्य सचराचरं ममादेहे गुडाकेशा यच्छान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वश्चार्यमयम् देवम् अनन्तम् विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि बाह्यसदृशिः सा उद्भवस्य महात्मनः तत्रैकस्तं जगत्कृष्णं प्रविभक्तमनेकदा अपश्यद्देवदेवस्य शरीरे पाण्डवस्थिता ततः विस्मयाविष्टः हृष्टरोमा धनञ्जया प्रणम्यातिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माणमेषां कमलासनस्थम् ऋषीन् च सर्वानुरगांश्च दिव्यान् अनेकबाहुधरवक्त्रनेत्रम् पश्यामि त्वां सर्वतोऽनन्तरूपम् नान्तन्न मध्यं न पुनस्तवादिम् पश्यामि विश्वेश्वर विश्वरूपा किरीटनं चक्रिणीं च तेजो राशिं सर्वतो दीप्तिमन्तम् पश्यामि त्वां धुर्निरीक्षं समन्तात् दीप्तानलार्कं दीप्तानलार्कद्युतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परन्निधानम् त्वमव्ययः शाश्वतो धर्मगोप्ताः सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि त्वां दीप्तहुताशुवक्त्रम् स्वतेजसा विश्वमिदं तपन्तम् ध्यावोऽपृथिव्यूरिमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः ध्यावोऽपृथिव्यूरिमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्टाद्भुतं रूपमुग्रन्तमेवेदम् लोकत्रयं प्रव्यतितं महात्मन् अमीहि त्वां सुरसङ्गा विशन्ति केचिद्भीताः प्राञ्जलयो गृह्णन्ते स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसुवो ये च साध्याः विश्वेश्विनौ मरुतश्चोष्मपाश्च
गन्धर्वयक्षा सुरसिद्धसङ्गाः वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्र नेत्रं महाबाहो बहुबाहुरुपाधं बहोदरं बहुदंष्ट्राकरालां दृष्ट्वा लोकाः प्रव्यथितास्तथाहम् नभःस्पृशं दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं नाविन्दामि शमं च विष्णो दंष्ट्राकरालानि च ते मुखानि दृष्टैव कालानलसन्निभानि दिशो न जाने लभे च दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवासा अमे च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवाव निपालसङ्गैः भीष्मद्रोणो सूतपुत्रास्ततोऽसौ सहास्मदीयैरपि योधमुख्यैः वक्त्राणि ते तुरमाणा विशन्ति दंष्ट्राकरालानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुद्यमाङ्गैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ते तथा तवामि नरलोकवीराः विशन्ति वक्त्राण्यभिविज्वलन्ते यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः स्तवापि वक्त्राणि समृद्धवेगाः लेलिह्यसे ग्रसमानाः समन्ताः लोकान् समर्घा वदनैर्ज्वलब्धिः तेजोभिरापूर्य जगत्समग्रं भासस्त्ववोग्राः प्रतिपन्ति विष्णो अख्याहि मे को भवानुग्रूपाः नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि क्षयप्रवृद्धः कालोऽस्मि लोकक्षयकृत् प्रवृद्धः लोकान् समाहर्तुमिह प्रवृत्तः ऋत्वेऽपि त्वां न भविष्यन्ति सर्वे एव स्थितः प्रत्यनीकेषु योधाः तस्मात्त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष राज्यं समृद्धम् मय्यैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया तात्वं जहिमा वितिष्ठाः युध्यस्य चेतासि रणे सपत्नान् एतच्छ्रुत्वा वचनं केशवस्य सञ्जय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतभीतः प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रवृत्त्यानुरज्यते रक्षांसि भीतानि दिशो द्रवन्ते सर्वे नमस्यन्ति च सिद्धगङ्सङ्गाः कस्माच्च तेन न मरेन्महात्मन् गरीयसे ब्राह्मणोऽप्यादिकर्ते अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्परं यत् सत्तत्परवियत् त्वमादिदेवः पुरुषः पुराणाः त्वमस्य विश्वस्य परन्निधानम् वेत्तासि वेद्यं च परं च धाम
त्वयं ततौ वा विश्वमनन्तरूपा वायुर्मोऽग्निर्वरुणः शशाङ्काः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वाः पुनश्च भूयोऽपि नमो नमस्ते नमः प्रवृष्टतस्ते नमः पुरस्तादत पृष्ठतस्ते नमोऽस्तु ते सर्वता हेव सर्वा अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सकेति मत्वा प्रभवै यदुक्तम् हे कृष्ण ये यादव ये सकेति अजानता महिमानन्तवेदम् मया प्रदात् प्रणयेन वापि यच्चावः सार्थमसत्कृतोऽसि विहारशय्यासने सनभोजनेषु एकोतवाप्याच्युत तत्त्वाक्षमये त्वाम अहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गरीयान् न तत्समोऽस्यभ्यधिकः कुतोऽन्यः लोकत्रयेऽप्यप्रतिमप्रभावा न त्वत्समोऽस्यभ्यधिकः कुतोऽन्यः लोकत्रयेऽप्यप्रतिमप्रभावा तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वाममीशमीढ्यम् पितेव पुत्रस्य सखेव सख्युः प्रियं प्रियार्यासीदेव सूढुम् अदृष्टपूर्वं ऋषितोऽस्मि दृष्ट्वा भयेन च प्रव्यतितं मनो मे तदेव मे दर्शय देवरूपम् प्रसीद देवेश जगन्निवास किरीटनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो महाभव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितामात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वं न वेदयज्ञादेनैर्न दानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपं शक्यः नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीरा मा ते व्यथा मा च विमूढभावः दृष्ट्वा रूपं घोरमिदृङ्गमेदम् व्यपेतभिः प्रीतमानः पुनस्त्वं तदेह मे रूपमिदं प्रपश्य सञ्जय उवाच इत्तर्जुनौ वासुदेवस्ततोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेतः प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवाप्यस्य रूपस्य नित्यं न दर्शिकाङ्क्षिणः नाहौ वेदैर्न तपसा न दानेन नाहौ वेदैर्न तपसा न दानेन न चेच्छया शक्यरुवेवं विदो द्रष्टुं दृष्टवानसि माय्यता भक्त्या त्वनन्वया शक्यः अहमेव विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमः
मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता मे भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये माम् नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः। एतक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र मगचिन्त्यं च कूटस्थमचलं ध्रुवम् सन्नियम्येन्द्रियग्रामम् सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्यानैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मन आदस्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव तवोद्धुं न संशयः। अत्र चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततोऽह मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्मा परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि तथैतादप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागम् ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासः ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागात् त्यागाच्छान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखं क्षमी सन्तुष्ट सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः प्रियः यस्मान्नो द्विजिते लोकानो द्विजिते च यः हर्षामर्षभवद्वेगैः युक्तो यः स च मे प्रियः अनपेक्षः सुचिर्दक्षः उदासीनो गतव्यतः सर्वारम्भः परित्यागी यो मद्भक्तः स मे प्रियः यो न रुष्यति न द्वेष्टि न शोचयति न काङ्क्षते शुभाशुभपरित्यागी भक्तिमान्य स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्ण सुखदुःखेषु समः सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतम् इदम् यथोक्तं पर्युपासते
श्रद्धदाना मत्परमाः भक्तास्तेतीव मे प्रियाः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः। सर्वधर्मान् परित्यज्य मामेकं शरणौ व्रज, अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः।